महासरस्वत्या इदं नमः। ॐ क्लीं ऋषिर्वाच स्वाहा। ॐ पराशुभ्रशुभ्राभ्यां सुराभ्यां। ॐ नमस्ते, नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु छायारूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी क्यामरा दृष्ट्वा शान्तिरूपेण संस्थिता, नमस्कारं करोतु। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु जातिरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु लज्जारूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ या देवी सर्वभूतेषु दयारूपेण संस्थिता, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ इन्द्रियाणां अधिष्ठात्रे भूतानां च अखिलेश्य भूतेषु सततं तस्यै व्याप्ते देव्यै नमो नमः स्वाहा। ॐ चित्तरूपेण जागृत्समेतद्व्याप्तस्थिता जगत्, नमस्तस्यै स्वाहा। ॐ नमस्तस्यै स्वाहा। ॐ नमस्तस्यै नमो नमः स्वाहा। ॐ सदाशिवैः पौर्णभैः संशयार्थासनेन्द्रेण गणेशदैविता करोतु सानुशुभैरेश्वरेष्वानि भद्राणि भेदजापद स्वाहा। ॐ यासां परञ्जोद्धरैक्रापरे अस्माभिरीशान् घरे नमस्यते राजस्मदा तत्क्षणमेव हन्तिन सर्वापरोभक्तिनं प्रभुभिः स्वाहा। ॐ ऋषिर्वाच स्वाहा। ॐ एवं स्वाभियुक्तानां देवानां तत्र पार्वती सर्वं ध्यायतो येदं धव्यात्मनन्दन स्वाहा। ॐ सा प्रवीतां स्वासुभ्रोद्भवद्रयतेन्द्रका श्रेयकोशकश्चाश्चासमुद्भूता अभिवीक्षिवा स्वाहा। ॐ स्तोत्रं ममेतत्क्रियते शुम्भरे पितराकृतेः देवैः समेतैः स्तनयैः शुम्भेन पराजितैः स्वाहा। ॐ शरीरकोशात् दत्तस्याः पार्वत्या निःसृताम्बिका कौशिकेत नमस्ते ततो लोकेषु गीयते स्वाहा। ॐ तस्यां निर्गतायां कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाद्रगताश्रया स्वाहा। ॐ ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं ददर्शिण्डो पिण्डश्च भृत्यो शुम्भनिशुम्भयो स्वाहा। ॐ ताभ्यां शुम्भाय च आख्याता सातीव सुमनोहरा काप्यास्ते स्त्री महाराज भासयन्ते हिमाचलं स्वाहा। ॐ नैव तादृक्वचिद्रूपं दृष्टं केनचिदुत्तमं ज्ञायतां कापसौरे विगृह्यतां च असुरेश्वर स्वाहा। ॐ श्रीरत्नमतिजार्वङ्गे द्योतयन्ते दिशस्पृशा सा तु तिष्ठति भवान् दृष्टमर्हति स्वाहा। ॐ यानि रत्नानि मणियोगजाश्वाधीनमि प्रभो त्रैलोक्ये तु समस्तानि भान्ति ते गृहे स्वाहा। ॐ ऐरावतस्मानीतो विनर्तं पुरन्दरात् पारिजातदृष्टायं तथैवोच्चैश्रवाहय स्वाहा। ॐ विमानं हंससंयुक्तमेतत्तिष्ठति रत्नभूतमिहानीत यदासीद्वेधसोद्भुतं स्वाहा। ॐ दशरेश महापद्मस्मानीतो धनेश्वरात् किञ्जल्कनेन्द्रोचाधर्मारामम्रानपङ्गजां स्वाहा। ॐ छत्रं देवारुणिङ्गेः काञ्चनस्रावितिष्ठते प्रभायं सुन्दरमरोयः परासे प्रजापते स्वाहा। ॐ मृत्योरुत्क्रान्तिदा नाम शक्रे सत्याहृता पाशस्थलितराज्यस्य भातस्थोपरिग्रहे स्वाहा।